अस्य श्री भगवतो महापुरुषस्य महाविष्णोः आज्ञया प्रवर्तमानस्य आद्य ब्रह्मणः द्वितीय परार्थे श्वेतवराहकल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्तमाने व्यावहारिक श्री आदिवराह क्षेत्रे वेंकटाचले अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीभूमि नीला समेतस्य श्री श्रीनिवासस्वामिनः कल्याणोत्सवं कर्म अंगं मम గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికలని, ప్రార్థనని స్వామివారికి విన్నవించుకోవాల్సింది. सह कुटुंबानां सह परिवाराणां सह बांधवानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थम् उत्तरोत्तर कैंकर्याणाम् अभिवृद्ध्यर्थं श्री श्रीनिवास स्वामी करुणा कटाक्ष वीक्षण परिपूर्ण सिद्ध्यर्थं लोकक्षेमार्थं कल्याणोत्सवम् आचार्य मुखेन अहं कारयिष्ये सर्वं श्रीनिवासार्पणमस्तु
प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ति यस्य द्रदवक्त्राद्याः पारसद्याः परिषदं विघ्नं निघ्नन्ति सततं विश्वक्सेनन्दमाश्रे तस्मात्तादिकं कर्मनिखिलं येन सूत्रदं तस्मै समस्तवेदार्थविदे विकनसे नमः श्रुतिस्मृतिनिधि पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तिदकं शुद्धं वन्दे श्रीविघ्नोर्णवं प्राणानायम्याम् ओं भूः ओं भुवः ओं स्वः ओं महः ओं ञः ओं तपः ओं सत्यम् ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ज्योतिरसां ब्रह्म भूर्भुवस्वरम् अस्यां सुबुधौ सदैव देवस्य भूतो नारायणस्य श्रीयःपदेवशात्मस्य श्रीभूनीलासमेतस्य श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिधिपरिस्नादि सर्वोत्तन्त्रपरिषदत्तं शान्तत्वं स पुण्यावाचकर्म करिष्यन् आदौ निर्विघ्नान्विसाप्यर्थं विश्वक्सेनाराधनं तदङ्गपूर्वे करकाराधनं करिष्ये ओं धारासप्तश्रमाण्डेषु सरस्वरित्सर्वूर्देषु अपोबृह्णन् बदिपादेश्ये गृणां नत्तागं सुचरगं शर्मा इदमापस्वा शुदमा शान्ता शान्तमा शुवा शुदमा पूता पुदमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृतामृतरसाः भूता ब्रह्म पवित्रेण भूता सूर्यस्रश्मिः आपो वायुदं सर्वं विश्वाभूतान्यापः प्राणावापः पशुवापो नमापो उदमापः सम्राडापो विराडापः स्वराडापः छन्दाविश्वापो ज्योतिविश्वापो यजविश्वापः सत्यमापः सर्वादेवतापो भूर्भुवस्वरापो अस्मिन् कुम्भेऽङ्गा सवित्रा वाहयामि एतेषदम्बरणे सहस्रमिज्ञाः पाठापिताः पुत्रा तेभ्योऽन्द्रसताद् विष्णुरिष्वे देवामुञ्चन्तमथ स्वस्त्या वरुणमावाहयामि प्रदेशमावाहयामि रक्ताम्बरधरमावाहयामि यादस्मृतिमावाहयामि वरुणाय नमः वरुणस्येदमासनं वरुणाय नमः पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदम् आचमनं समर्पयामि एते प्लवस्त्रोत्र्याभरण उपवेत पुष्पगन्ध धूपदीप अलङ्कारार्थाः इमेक्षता सर्वोपचाराः सर्वतीर्थलं पुण्यं पावनं सर्वकारणं विष्णुपादोद्भवं शुद्धं सर्वमङ्गलदायिना करिष्यमानसकर्मणा निर्घ्नेन समाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं च दर्बाहुं शङ्कचक्रसंनितं ज्ञाप्तिं सङ्केतं शुष्पर्दवाहनं पूर्वाषाढोद्भवं देवं दक्षिणाकमर्चयेत् आग्नेयोऽस्माद्दिदामेत्वाश्वेदात्तं यथोत्सम्भोः वैराजन्ते स तन्निधत्तां वृषावदिशोऽवदानावनादि यामे स्थान् दन्दान् दातु ओं भूः पद्मागारण्डे सक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्पत्नीं सूत्रवतीमावाहयामि वामे ज्यामावाहयामि तत्पत्नीस्य सक्सेनस्येदमासनं विश्वक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि विश्वक्सेन स्मृता राजा भगवान् सर्वकर्मणा तस्मान्यानुभासेता कर्मणान् विघ्नान्ति आरम्भे कर्मणान् पुष्टे विज्ञानान् परिसमाप्य कुर्यात् सर्ववारस्य विश्वक्सेनस्य भोजनं भगवद्भिरङ्गनाथः पुण्यः पुण्याहं वाचयिष्ये ओं वाचदां सुपुण्याहं करोमि कुरुष्व स्वस्तप्रोक्षतम् अस्तु प्रजापतिप्रियतां प्रियतां भगवान् प्रजापति शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि ओं अतो देवाः वन्तनतो विष्णुर्विचक्रमे पृथिव्याः सप्तधाभिः इदं विष्णुर्विचक्रमे त्रेधानिदेवतं समूढमस्य वागुंसरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि कारयन्ये विष्णोः कर्माणि पश्यतेतो वृतानि पश्यति इन्द्रस्य सखाः तद्विष्णोः परमं पदं सदा पश्यन्ति सूर्यः दिवीव चक्षुरातनं तद्विप्रासो विपन्यवोजार्ध्रवागं दत्सविन्दते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणसस्तिरस्य द्रविणोदा सुरेश प्रगिंसते द्रविणोदा वीरवदेशन्नो द्रविणोधाराः अस्ति दीर्घमायुः यत्पुण्यं नक्षत्रं तद्वत्कर्विता भविषं यदा वै सूर्योदयति अतनक्षत्रं नयति यावत् तत्सूर्यो गच्छेति यत्तद्धन्यं पश्येति तावत् कुरुतेत्कार्ये स्यात् पुण्याः एव कुरुते ओं भूः अतिपुरोक्तविष्टायामस्यां सुधौ श्रीपदाज्ञावत्कैर्भं श्रीमन्नारायणपितत्वं श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिस्ना सर्वोत्तन्त्रविषयतत्वं शान्तत्वं स पुण्यावाचकर्मणि पुण्यां ब्रुवन्तोः ब्रुवन्तु पुण्याहं कर्मणोऽस्तु कर्मणा पुण्यां ब्रुवन्तोः ब्रुवन्तु पुण्यां कर्मणोऽस्तु कर्मणा पुण्यां ब्रुवन्तोः ब्रुवन्तु पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रोऽर्धस्वास्तनः पूषा श्वेदाः स्वस्ति नस्तार्क्ष्वारिष्टेमि स्वस्ति न बृहस्पतिर्ददातु ओं भूः अतिपुरोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिस्ना सर्वोत्तन्त्रविषयतत्वं शान्तत्वं स पुण्यावाचकर्मणि स्वस्तिं ब्रुवन्तोः ब्रुवन्तु कर्मणे स्वस्ति
कर्मणा स्वस्तिं भ्रवन्तो भ्रवन्तु कर्मणे स्वस्ति कर्मणा स्वस्तिं भ्रवन्तो भ्रवन्तु कर्मणे स्वस्ति रुद्ध्यास्माभ्यै नमसां सद्यां तरन्देवं मित्रदयेन्नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतञ्जीयं सदस्वीराः ओं भूः अतिपुरोक्तिष्ठायां स्वां श्रीनिवासस्वामिनः वैवाहिकर्माङ्गं स्थण्डिलपरिवेशना श्रोत्तन्त्रविषत्तं शान्तत्वं सपुण्यावातिर्मणि वृद्धिं भ्रवन्तः भ्रवन्तु कर्मरुद्धतां कर्मणवृद्धिं भ्रवन्तः भ्रवन्तु कर्मरुद्धतां कर्मणवृद्धिं भ्रवन्तः भ्रवन्तु कर्मरुद्धतां वृद्धिः समृद्धिः पुण्या समृद्धिः आपोहिष्टामय भोस्तान ऊर्जेदातना महेरणाय चक्षुषे योपस्वतमार्दस्तस्य भार्यदेनः उषतीर्यो मात्रः तस्मारङ्गमावो शिक्षयाय जन्मधः आपो जनेथा जनः हिरण्यवर्णाश्च पावकायास जातः कस्य भोजाः सुन्दरः अग्निया गर्भं दद्रेविरूपास्तान् आपस्सग्रश्चानाभवन्तु पवमानस्वर्चनः पवित्रेण विचर्षणिः यः पोता सवनात्मा पुनन्तमादेव जनाः पुनन्तमनवाधिया पुनन्त विश्वायुवः जातवेदः पवित्रवदे पवित्रेण पुनाहिमा शुक्रेण देवदित्ते अग्ने कृत्वा कदम्रणु येन देवाः पवित्रेण आत्मानं पुनते स्वाह तेन सहस्रधारेण पवमान्यः पुनन्तमां प्राजापत्यं पवित्रं तदाद्यां गम्भीरन्मयं येन ब्रह्मविदावयं पूतं ब्रह्म पुनीमहे इन्द्रस्तुनिति सहमापुनातु सोमस्तस्यावृणः समीक्षाः यमो राजाः प्रवणाभिः पुनात्मा जातवेदा मूर्जयन्त्वापुनातु तच्छयोरावृणीमहे गाते यज्ञाय गाते यज्ञवते दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगात भेषजं षण्णो अस्तद्विपदे षञ्चतुष्पदे ओम शांति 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 प्राचाहान्ति देवार्त्र्या मार्जयन्तां दक्षिणाजान्ति स्मासाः पुत्रा मार्जयन्तां प्रतीच्यान्ति ग्रहाः पशुवा मार्जयन्तां उदीच्यान्तिश्चा भोषदया वनस्पतयः मार्जयन्ताम् ऊर्ध्वायाः मिति यज्ञसंवत्सरो यज्ञवतिर्मार्जयन्ताम् उदोदरादरैर्नागेभ्यो मार्जयन्ताम् वासो अश्वदे प्रजानि हस्मान् स्वावीशो नमिव भुवनः यत्तेमहे प्रजन्नो शस्वस्ने दद्दपदे शंसदपदे वासो शक्मया संसदा ते सक्षिमयि तैरन्या गातुमत्याः आवक्ष्यमुद्योगे वृन्नो यूयं पातस्तस्तभिः सदा नः अमेवः वासो अश्वदे विश्वारूपाण्याविशन्ने सशासेवयेदिनः अनोरणीयान् महतोमहीयानात्मा गुहायानीतोऽस्यन्तः तमः कदम्बस्सति वेदशोको धातुः प्रसादान् महिमानमीशं सप्तः प्राणाः प्रवन्ति सप्ताः सप्ताच्च सवितः सप्तजिह्वाः सप्त इमे लोका ये चरन्ति प्राणाः गुहास्यां नीताः सप्त सप्त अतः समुद्राग्रे सर्वे सान्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयो रसाश्च स्त्रीणीषु भूता तिष्ठत्यन्तरात्मा ब्रह्मादेवानां पदवीः कवीनां ऋषविप्राणां महिषो मृगाणां सेनो घ्राणागस्वैतनागस्वमः पवित्र मत्येतरे भन्नीं वरुणाय नमः सक्सेनाय नमः पुनः पाद्याचुं समर्पयामि वरुणाय नमः सक्सेनाय नमः ताभासा गुरोभार निवेदयामि ताम्बूलं समर्पयामि सुवर्णपुष्पक्षणां समर्पयामि सक्सेनाय नमः वरुणाय नमः शोभनार्थं क्षेमाय पुनरागमनाय च
प्रतिष्ठायामस्यां श्रुतौ श्रीभवताज्ञाभवत्यरं श्रीनारायणतत्तं श्री श्रीनिवासस्वामिनः वैवाहिकोत्सर्माङ्गं प्रतिसरदेवतापूजां च करिष्ये। ओम शन्नोन् सत्तां सुसौर्जार्तां स्वयंभरक्रीं तीं ताय नागराजमावाहयामि सहस्रेशमावाहयामि शेषमावाहयामि अनन्तमावाहयामि तत्सर्वदेवताभ्यो नमः। इदमासनम् इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाच्यं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि। हरिः ओम। स्वस्ति नः वेदामश्वना भगत् स्वस्ति देवेर्नः स्वस्ति पूषां सरोदात्नः स्वस्ति द्यावाः पृथिवी सुचेतनाः स्वस्तये वायुपभ्रामहे स्वं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तेः स्वस्ति आदित्यासो भवन्तुनः विश्वे देवानो अद्या स्वस्तेः वैश्वानरो वसुरग्निः स्वस्तेः देवाः वन्त्रिभुवः स्वस्तेः स्वस्ति नो रुद्रः पात्वं वसः स्वस्ति मित्रावरुणाः स्वस्ति वत्यरेवति स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नः इते कृते स्वस्ति बन्धामनुचरेम सूर्या चन्द्रमसामिव पुनथाताघ्नता जानता सङ्गमेमहि स्वस्तेनन्तार्क्षमरिष्टनेमिं महद्भूतं वायुसं देवतानाम् असुरघ्नमिन्द्रासकं समत्सु बृहद्यजो नापं वारुहेम अम्हों च माङ्गिरा सञ्जयं च स्वस्त्यात्रेयं मनसा साक्षं प्रेतपानिशरणं प्रपद्ये स्वस्तं बाधे स्वयन्नोऽस्तु शुभगं शुभम्।
इष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गम् आघार होमकर्म ऋषि ओम यतोन्विन्द्रं समाहं शुद्धं शुद्धेन साम्नाः शुद्धैरुक्तैर्वाहार्धांशं शुद्धाशीर्वाहान्मुक्तु मयि देवाद्रेणमागन्तां देव्याहोतारं पूर्वैरिष्टास्याम तन्माशिविराः मह्येजन्तं यानहव्याकूतसत्यामन सौम्यस्तु येन मान्गाहं कथमर्चनाहं विश्वे देवासो अधिवोचदामि उद्धन्यमानमस्यामेत्यां पापानमजमानस्यन्तु शिवानुसन्तु प्रदस्तस्यन्ना माता पृथिवीतोकसाते तत्सर्वरेहेण्यं भर्गो देवस्तु ध्यायो न प्रचोदयात् जातवेद भुवनश्रेत हिंसतपसोज्जनिषदेः अग्निमश्वत्थाधव्यवागिं समीगर्भार्जनव्यामयो भूः उपावरोह जातवेदः पुनस्तं देवेभ्यो हव्यं वह न प्रजानन् आयुः प्रयागं रयिमस्मासदेजस्रोदितेन ज्ञारोहातानवर्धयारिं मयि गृह्णाम्यग्रेऽग्निं रायस्पोषाय सुप्रियास्त्वाय सुवीर्याय ऐतेन मनुस्व अनुमतेन मनुस्व सरस्तेन मनुस्व देवहृदप्रसव ब्रह्मजज्ञानं ब्रह्मसाध्विमस्रज वेनावः सबुद्ध्यापमासु विष्टासश्चवनमतस्व ब्रह्माणमावाहयामि प्रजातिमावाहयामि पितामहमावाहयामि हिरण्यगर्भावाहयामि ब्रह्मस्येदमासनं सोमो देवं सोमहरवन्तमानं सोमो वीरङ्करं ददातु साधन्यं थिगं सभें त्रिस्राणं यदा तस्मै सोमावाहयामि यज्ञाङ्गमावाहयामि हिन्दुमावाहयामि चन्द्रमावाहयामि सोमस्येदमासनं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावध्यत्नागस्तुष्टेजमानोऽस्तु सप्तर्षीनागं सुदाम्यत्रलोकस्तत्रेवं यज्ञं ओं प्रोक्ष सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावध्यत्नागस्तुष्टेजमानोऽस्तु सप्तर्षीनागं सुदाम्यत्रलोकस्तत्रेवं यज्ञं यजमानच्छदेहि ओं प्रोक्ष पवित्रेः स्थ वैष्णव्यस्थ अग्नेः स्थ वायुभूतेस्थ विष्णोर्मनसा भूतेस्थ अग्निस्थ पावनेस्थ परशरस पवित्रेः स्थ वैष्णव्यो देवसवितप्रसपनात् त्वच्छिद्रेण पवित्रेण वसोत् सूर्यस्रश्मिरापो देवीरग्रे भुवोग्रे भुवोग्रिं यज्ञं नेता यज्ञपतिं दत्त युष्मानिन्द्रवत्तूर्ययूयमिन्द्रं दत्तां देवेभ्यः विष्णोस्तुभोऽसि श्रुतासि घृतासि ध्रुवासि तारुणासि वानस्पत्यो देवेभ्यः सन्दस्व ब्रह्मण्णवः प्रणेष्यामि यजमानवातं यच्छ प्रणययज्ञं देवतावध्यत्तन्नागसृष्टे यजमानोऽस्तु सप्तर्षीनागं सुतामित्रलोकस्तत्रेवं यज्ञं यजमानच्छदेहि ओं प्रणय सोमापः प्रणेष्यामि यजमानवातं यच्छ प्रणययज्ञं देवतावध्यत्तन्नागसृष्टे यजमानोऽस्तु सप्तर्षीनागं सुतामित्रलोकस्तत्रेवं यज्ञं यजमानच्छदेहि ओं प्रणय को वह प्रणयतु स वह प्रणयत्वापो देवी प्रणयानि यज्ञगं सगं साधयन्तनः यदं वदन्ति हे गतपुष्टावदागसहस्रभूषं यजमानेऽन्यञ्चति को वो नक्तु स वो नक्तु समयन्तान् देवीरिषः पात्रान् देवयज्ञायैः दक्षिणप्रेदो ब्राह्मण तीर्थेन प्रजातिमावाहयामि ब्रह्माण्डमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोममावाहयामि प्रजापतिमावाहयामि ब्रह्माण्डमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मरुतमावाहयामि रुद्राणावाहयामि अभवस्पृश्य ओं श्री महाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनामावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवता सोमावाहयामि औपासने यज्ञमावाहयामि यज्ञेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतिष्ठनभामि इन्द्राष्टनभामि अग्नेष्टनभामि सोमाष्टनभामि अग्नेष्टनभामि सोमाष्टनभामि अग्निशोमाभ्याञ्जष्टनभामि प्रजापतेष्टनभामि ब्रह्मणेष्टनभामि इन्द्राष्टनभामि वसुभ्योष्टनभामि मरुद्भ्योष्टनभामि रुद्रेभ्योष्टनभामि अवपस्पृश्य ओं श्री महाविष्णवेष्टनभामि मित्राष्टनभामि वरुणाष्टनभामि आदित्येभ्योष्टनभामि अश्वभ्याण्डष्टनभामि भूष्णेष्टनभामि कक्षाष्टनभामि कक्षदेवता सोमाष्टनभामि औपासयज्ञाष्टनभामि यज्ञदेवतेभ्यो देवेभ्योष्टनभामि सर्वदेवेभ्योष्टनभामि आज्यं त्रिप्रतिश्रयामि चरुं त्रिप्रतिश्रयामि अग्ने ज्योतिषि समिति स्वाहा अमृतं सुवारुणंसि अन्तर्दं रक्ष अन्तर्धारादयः प्रतिष्ठा रक्ष प्रतिष्ठारादयः चिक्वस्वाम्ना त्वच्छिद्रेण पवित्रेण वसोत् सूर्यसरस्वती स्वाहा वाक्पतिस्वाम्ना त्वच्छिद्रेण पवित्रेण वसोत् सूर्यसरस्वती स्वाहा देवस्ता सविताम्ना त्वच्छिद्रेण पवित्रेण वसोत् सूर्यसरस्वती स्वाहा मूलाग्राभ्यां कृतं स्पर्शयित्वा अध्यक्ष अक्षता जर्मिरिमामे जिष्टया धनसन्ते काच शतं च सहस्रं चायतं च
वायुवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः सोमाय नमः अग्ने नमः जातवेसे नमः सहोसे नमः वरप्रसे नमः पंक्तिरासे नमः विसर्प्रिये नमः वैश्वानराय नमः अग्निपुरुषाय नमः अयतेन मन्यस्वा नुमतेन मन्यस्वा सरस्तेन मन्यस्वा देवसवितः प्रसवा षष्टिशतसहस्राः नितमक्षमर्भदमानया अयन्त्यत्मात्मा जातवेदे स्थिने सवधे जयद्वतेजास्मान् प्रजया पशुभिर्ब्रह्मोत्सेनान्नाद्येन समेध्य अस्मिन् औपासनागुण्डे ब्रह्मन् समितम् आधास्ये आधस्व समेधय स्वाहा वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा निरित्यादेशानान्तम् इंद्राय स्वाहा अग्नेये स्वाहा सोमाय स्वाहा युक्तो वह जातवदपरस्तादग्ने दक्रमक्रियमाणं यथेदं त्वङ्भिषग्वेदिशासिकत्ता त्वयागाश्वान्पुषात् सनेम स्वाहा यातिरश्च निपद्येऽहं विदृणीयति तान्ताधारयामहग् स्वाहा सकमराधिन्यै देव्यै स्वाहा प्रसादिन्यै देव्यै स्वाहा ओं भू स्वाहा ओं भू स्वाहा ओं स्व स्वाहा ओं भूर्भुवः स्व स्वाहा सत्येन त्वाभ्यान्दस्ते वक्ष्या अग्नेय स्वाहा सोमाय स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा विश्वेभ्यो देवेभ्य स्वाहा सर्वाभ्यो ज्योताभ्य स्वाहा ओं भू स्वाहा ओं भू स्वाहा ओं स्व स्वाहा ओं भूर्भुवः स्व स्वाहा अयतेन मग्गस्थाः अनुमतेन मग्गस्थाः सरस्तेन मग्गस्थाः देवसवितः प्रासावीः ओं भूः अतिपुरोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गम् आधार होमान्ते स्वरमन्तरपर्यातृणात् प्रास्तात् समतो देवादिवैष्णवं होष्ये अयतेन मन्यस्वा अनुमतेन मन्यस्वा सरस्तेन मन्यस्वा देवसवितः प्रसवा ओं मतो देवाः मन्त्रतो विष्णुचक्रमे पृथिव्या सप्तधां विस्वाहा इदं विष्णुचक्रमे त्रयधानं देवतं समूढमस्य वागुंसरे स्वाहा त्रीणि पदाचक्रमे विष्णुगोपादाभ्यः ततो धर्माचार्यन् स्वाहा विष्णोः कर्माणि पश्येतोः वृतानि पश्यसि इन्द्रस्य सखा स्वाहा तद्विष्णोः परमं पदं सदा प्रसन् सूर्यः दिवि वचक्षरादग् स्वाहा तद्विप्रासो वन्यवोचार्ध्रभागं दत्सविन्दते विष्णोर्जत्परमं पदग् स्वाहा ओं भू स्वाहा ओं भू स्वाहा ओं स्व स्वाहा ओं भूर्भुवः स्व स्वाहा अयतेन मग्गस्थाः अनुमतेन मग्गस्थाः सरस्तेन मग्गस्थाः देवसवितः प्रासावीः మీకు మీకు నమరును మిక్కిలి వేడుకలెల్ల కైకొని నేమెల్ల చూడగంటిమిగదే మీకు మీకు నమరును మిక్కిలి వేడుకలెల్ల కైకొని నేమెల్ల చూడగంటిమిగదే మీకు మీకు నమరును మిక్కిలి వేడుకలెల్లా సింగారరాయడుగదే చిత్తజగురుడుగదే సింగారరాయడుగదే చిత్తజగురుడుగదే అంగవించి నిన్ను పెండ్లాడినవాడు సింగారరాయడుగదే చిత్తజగురుడుగదే అంగవించి నిన్ను పెండ్లాడినవాడు బంగారు పతిమవు పాలవెల్లి కూతురవు బంగారు పతిమవు పాలవెల్లి కూతురవు అంగన నీవు దేవులవైతివిగదే అంగన నీవు దేవులవైతివిగదే మీకు మీకు నమరును మిక్కిలి వేడుకలెల్ల కైకొని నేమెల్ల చూడగంటిమిగదే మీకు మీకు నమరును మిక్కిలి వేడుకలెల్లా కాంచన పూతడు
దట్టివాడు కౌస్తుభంపు మణివాడు కాంచనపు దట్టివాడు కౌస్తుభంపు మణివాడు మంచితనమున నీకు మగడుగదేవాడు కాంచనపు దట్టివాడు కౌస్తుభంపు మణివాడు మంచితనమున నీకు మగడుగదేవా స్త్రియాంశః ముష్కయోరదాత్సం కామస్య తృప్తిమానందం తస్యాగ్నిభాజేవమాః మోదః ప్రమోదానందః ముష్కయోర్నితస్వః కృత్యైవ కామ్యస్య తృప్యాణి దక్షిణానాం ప్రతిగృహే ఘృణాహి ఘృతవతి సవితరాధిపత్యై పయస్సుతిరంచరాశానోऽस्तु ధ్రువాదిశాం విష్ణుమత్నిఘోరాస్యేషానాసా సోయావనోతా బృహస్పతిర్మాతరిస్రోత వాయుస్సంధవానావాతాదినో గృహంతు ఇష్టంబో దివో వరుణః పృథివ్యాశేషానాం జగతో విష్ణుపత్నీ శ్రౌతస్మార్తాదికం కర్మనిఖిలం మేనసూత్రం తస్మై సమస్తవేదార్థ విదే విఘ్నసే నమః ప్రతిస్మృతి నదీ పూర్ణం శాస్త్రగల్లాల సంకులం విష్ణుభక్తిదకం శుద్ధం వందే శ్రీవిఘ్నోర్ణవం అథ భగవతో మహాపురుషస్య శ్రీమదాది నారాయణస్య అచింత్యా పరమశక్త్యా భ్రియమాణస్య మహాజలౌఘస్య మధ్యే పరిభ్రమాణానాం అనేక కోటి బ్రహ్మాండానాం జగతమే పృథివ్యప్తేజ వాయువాకాశాహంకారమదవ్యక్తాఖ్య సప్తావృణేరావృతే అస్మిన్ మహతి బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానందాష్టదిగ్గజోపరి ప్రతిష్ఠితానాం అతల వితల సుతల నితల ప్రతల మహాతల సాతల తలాతల సప్తపాతాళాక్ష సప్తలోకానాం ఊర్ధ్వభాగే భూలోక భూర్లోక సువర్లోక మహర్లోక జనాలోక తపోలోక సత్యలోకాక్ష షల్లోకానాం అధోభాగే మహానాళాయమానస్య ఫణిరాజస్య శేషస్య సహస్ర ఫణామణిమండలమండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రతీకాఖ్యాష్టదిగ్దండి సుండాదండోత్తంబితే అమరావతి తేజోవతి సంయమని రక్షోవతి సింధుమతి గంధవత్యలకావతి యశోవతి ఇత్యష్టదేవపురీ విరాజితే ఇంద్రాగ్నేయమనిర్త్య వర్ణవాయు కుబేరీశానాఖ్య అష్టలోకబాలక పరిపాలితే లోకాలోక జలవలయితే లవనేక్షసురా సర్పిదతి క్షీరశుద్ధోదకాఖ్య సప్తార్ణవ పరివృతే జంబూప్లక్ష కుశక్రవంచ సాగతాన్మళి పుష్కరాకాక్ష సప్తద్వీపద్వీపితే మాహేంద్రమలయ సహ్యదృక్తమదృక్తమద్వింధ్యపర్యాత్రాఖ్య సప్తకుల పర్వత విరాజతే భారత కింపురుషహారీ లాభృతభద్రాశ్రకేతు కమాలక రమణక కురువర్షాఖ్య నవర్షాణం మధ్యే భరతవర్షి మహాసరోవరాకార పంచాశత్కోటి యోజన విస్తీర్ణ భూమండలే లక్షయోజన విస్తీర్ణ జంబూద్వీపే దండకారణ్యే ప్రజాపతి క్షేత్రే కర్మభూమౌ అవంతి కురుక్షేత్రాది సమభూమధ్యరేఖాయాः పూర్వదిగ్భాగే శ్రీ ఆదివరాహ క్షేత్రే మమ అనేక జన్మసు హ జన్మని చ ఏతక్షణపర్యంతం బాల్య యౌవన కౌమార వార్ధికేషు రహసి ప్రకాశే చ ఆవృత్త అనావృత్త మహాపాతకాది సమస్త దురితక్ష్యార్థం దశపూర్వేషాం దశాపరేషాం మత్వంశానాం మాతృవంశానాం సర్వేషాం పితॄణాం కుంభీపాకలోహితదామాత్ సంఘాతవ కాలసూత్రాది విదేభ్యో మహాఘోరేభ్యో నరకేభ్యః ఉత్తీర్య తిలైశ్వరమండపర్యంతం కృతరాశేర్వసహస్రావసానే ఏకైక తిలాపకృష్ణక్రమేణ సర్వరాశ్రమసంహితకాలే శ్రీహరిలోకే నివాససిద్ధ్యర్థం త్రిగుణీకృత అగ్నిష్టామత్రాప్తాప్తోర్యామ శాంతవనవాజపేయపౌండరీకాశ్వమేధాది శతకృత పుణ్యఫలావాప్త్యర్థం ఆమోద ప్రమోద సమ్మోద వైకుంఠాఖ్యలోకేషు సాలోక్య సారూప్య సామీప్య సాయుజ్య చతుర్విధ మోక్ష సిద్ధ్యర్థం పరవ్యూహ అంతర్యామి అర్చావతార స్వరూపరుణైః భృగ్వాదిభిర్మన్వాదిభిర్దివ్యవశిష్టాదృత్తగృహ కన్యాదానకల్పోక్త కన్యాదాన మహాదానం కరిష్యే అస్య శ్రీమదాది నారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య శంఖచక్ర గదా పద్మాంకిత కోటి సూర్య ప్రకాశకస్య శ్రీమతో వైకుంఠ నాయకస్య శ్రీమద్వైఖానస ఆగమోక్త ప్రకారేణ ఆంగీరత భారస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య పరవ్యూహమంతర్యామి అర్చావతార రూపస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణో నత్రే ఆంగీరత భారస్పత్య భారద్వాజ
त्रयार्षेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रय कर्मणो ख्यातिवशात् उत्पत्तिस्थितिलय कारणभूतस्य श्री महाविष्णोः परवासुदेव शर्मणः पौत्राय आंगीरद बृहस्पत्य भारद्वाज त्रयार्षेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवतागण निकुट मकुट मणिगण विजृंभित पादार विंदस्य श्री महाविष्णोः आदिनारायण शरणः पुत्राय आंगीरद बृहस्पत्य भारद्वाज त्रयार्षेय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरण भूषिताय कौस्तुभालंकृताय दिव्य पीतांबरधराय निजावताराय स्वर्ण गरुडवाहनारूढ़ाय अचिंत्य दिव्याद्भुत नित्य यौवन स्वभाव लावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनो श्रवण नक्षत्रे मकर रासु जाताय श्री श्रीनिवास स्वामी परब्रह्मणे वराय ऋग्यजुस्साम धर्मण सकल वेदाध्यायिनीं भार्गवच्चवनाप्नुवानारुवेदल वंचार्षे प्रराणित भार्गवसगोत्रोद्भवीं सर्वालंकारवतीं सुरांगना संसेविता पादारविंदां श्री महाविष्णोः वक्षस्थल निवासिनीं अनंतगुणात्मिकां भृगो संकल्पतनयां भार्गवीं उत्तर फल्गुनी नक्षत्रे कन्या रासु जातायां श्री श्रीदेवी नाम्नीं इमां कन्यां वृणीद्वमे दास्यामि ऋग्यजुस्साम धर्वण सकल वेदाध्यायिनीं काश्यपावत्सारण त्रयार्षे प्ररान्वित काश्यपगोत्रोद्भवीं सर्वालंकारवतीं सुरांगना संसेविता पादारविंदां श्री महाविष्णोः अत्यंत मनोहरीं कश्यप प्रजापतेः संकल्पतनयां काश्यपीं रेवती नक्षत्रे मीनरासु जातायां श्री भूदेवी नाम्नीं इमां कन्यां वृणीद्वमे दास्यामि कन्यां कनकसम्पन्नां कनकाभरणैरुदां दास्यां विष्णवे तुभ्यं ब्रह्मलोकं जयेष्या कालंकृतां मां साध्वीं सुशीलाय सुमेधसे प्रेतोऽहं प्रेक्ष्यामि सर्वकाम्यार्थसिद्धये विश्वम्भरा विश्वरूपा ताद्गुण्य सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणात् कमलापतिः कन्यादानसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु
प्रजापतिस्तोमगं राजा नमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत तथा सीता सावित्री सुमङ्गलीर्यं मधुरिमागुं सवेदपश्यत सौभाग्यमत्वयि दत्तायाधास्तं विपरेतन श्रिये जातश्रिय निर्याय श्रियम्बयो चरदिभ्यो दाति श्रियम्बसानामृतत्तमायन् भवन्ति सत्या समितां दद्रौः श्रीदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु प्रजापतिस्त्वामगं राजा नमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथा सीता सावित्री सुमङ्गलीर्यं मधुरिमागुं समेतपश्यत सौभाग्यमत्वयि दत्त्वाजादास्तं विपरेतन मेधिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवीः ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः भूदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु గోవింద హరి గోవింద దేవుడొక్కడే మాకు దిక్కుగాని దేవుడొక్కడే మాకు దిక్కుగాని అవనెవరును లేరు కతలింతే కాని దేవుడొక్కడే మాకు దిక్కుగాని కావనెవరును లేరు కతలింతే కాని దేవుడొక్కడే మాకు దిక్కుగాని దిక్కుగాని గోవింద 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 పచ్చి ఒళ్ళు మోచితిమి పాపమెల్లా చేసితిమి తెచ్చిన మీదటి శుద్ధులు ఏటివో కాని పచ్చి ఒళ్ళు మోచితిమి పాపమెల్లా చేసితిమి తెచ్చిన మీదటి శుద్ధులు ఏటివో కాని రచనబడే మా గుట్టు రమణుల చేతబెట్టు గోవింద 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 రచనబడే మా గుట్టు రమణుల చేతబెట్టు అచ్చమై देवसविता प्रसभा अग्निरेत प्रथमो देवतानागुंसोः सब्राह्मणच्युतमुत्यभाषात् तदेकं राजा वृणोन्मन्यतामथेगोस्त्रीपुत्रमहन्नरोधात् स्वाहा इमामग्न्यस्त्राताङ्गारः पत्यः पर्यामञ्चतमुत्यभाषात् तदेकं राजा वृणोन्मन्यतामथेगोस्त्रीपुत्रमहन्नरोधात् स्वाहा इमं मे वर्णस्य देहे मध्वाचमुडिया त्वां वत्सराचके स्वाहा तत्त्वाजां ब्रह्मणा वन्दमानस्ताशाः स्तेजमानो विर्भिः अहेडमानो वर्णेह भोद्रिहं समान आयुः प्रमोसि स्वाहा तन्नाग्ने वर्णस्य विद्वान् देवसेडवयासिष्ठाः यजिष्ठो पण्डितमस्सोषितानो विश्वाद्वेषांसि प्रमुत्य स्वाहा तत्तन्नाग्ने मो भवति नेतस्योऽस्याप्सव्यष्टौ अवयक्षणो वर्णगम्राणो बिहिमृडिं सुभो नेध स्वाहा त्वमग्ने अयास्ति आसन्मनसा यतः अयासन् हव्यमूषेयानो देहि वेजग् स्वाहा ओं भू स्वाहा ओं भो स्वाहा ओं सो स्वाहा ओं भूर्भुवः स्वः स्वाहा ऐते नमस्था नमते नमस्था सरस्ते नमस्था देवसवितः प्रासावीः
ओम भूः अतिपुरोत्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमं होषे ऐतेन मुनिस्वा नमतेन मुनिस्वा सरस्वतेन मुनिस्वा दिव्यविदप्रसुभा इमां लाजान्ति आज्यमभिगाज्याम् इमां लाजानपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यताम् यन्नारिव ब्रूते अग्नौ लाजानवन्ति दीर्घायुरस्तरेपदरे दन्ताम् ज्ञातयो मस्वाहा उदाजसा स्वायुषोदोहदेनागुमृषेणोत्पर्जन्यस्य सुष्मेण दस्तामृतागुम् अनु विश्वावदत्तया वयं धारावधन्या इव अतिगाहे महेद्विषः इमां लाजानपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यताम् यन्नार्यबब्रूते अग्नौ लाजानवन्ति दीर्घायुरस्तरेपदरे दन्ताम् ज्ञातयो मस्वाहा उदाजसा स्वायुषोदोहदेनागुमृषेणोत्पर्जन्यस्य सुष्मेणोदस्थामृतागुम् अनु विश्वावदत्त्वया वयं धारावधन्या इव अतिगाहे महेद्विषः इमां लाजानपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यताम् यन्नार्यबब्रूते अग्नौ लाजानवन्ति दीर्घायुरस्तरेपदरे दन्ताम् ज्ञातयो मस्वाहा उदाजसा स्वायुषोदोहदेनागुमृषेणोत्पर्जन्यस्य सुष्मेणोदस्थामृतागुम् अनु विश्वावदत्त्वया वयं धारावधन्या इव अतिगाहे महेद्विषः ओम भुव स्वाहा वगुं स्वाहा ओम भूर्भुव स्वाहा ऐतेन मगस्थाः नुमतेन मगस्थाः सरस्तेन मगस्थाः देवसवितः प्रासावीः ओम भूः अतिपुरोत्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमान्ते स्वरमन्त्रपर्यादरणात् प्रास्तात् तमतो देवादिवैष्णवं होष्ये ऐतेन मुनिस्वा नुमतेन मुनिस्वा सरस्तेन मुनिस्वा देवदप्रसुभा अतो देवाः वन्दनतो विष्णुचक्रमे पृथिव्या सप्तधां विश्वाहा इदं विष्णुचक्रमे त्रिधानदेवतं स्वां श्री स्वाहा त्रीणि पदावचक्रमे विष्णुगपादाभ्याः धर्मान् धारयन् स्वाहा विष्णोः कर्मान् वसेतोः व्रतान् वस्ति इन्द्रस्य सखा स्वाहा तद्विष्णोः परमं पदं सदा संसूर्यः दिवि वचक्षुरादग् स्वाहा तद्विप्रासो पुण्यवो जार्धभागं दत्सविन्दते विष्णोर्यत्परमं पदग् स्वाहा ओं भू स्वाहा ओं भू स्वाहा ओं सो स्वाहा ओं भूर्भुव स्वाहा ऐतेन मगस्थाः नुमतेन मगस्थाः सरस्तेन मगस्थाः देवसवितः प्रासावीः ओं भूभद्विरोत्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं कर्मसाफलसिद्धं पुरुष्टात् तन्त्रं करिष्ये तेन मुनिस्वा नुमतेन मुनिस्वा सरस्तेन मुनिस्वा देवदप्रसुभा यतस्य कर्मणोत्तिरितं विद्यानेन महाकरम् अग्निश्चष्टार्थं करोतु स्वाहा अग्नेः षष्ठगते स्वतावतावतेनां कामानाग समुद्रित्रे स्वाहा अग्नेः स्वाहा अग्नेर्नादाय स्वाहा अग्नेर्नमते स्वाहा प्रजापते स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यो स्वाहा सर्वाभ्यो देवताभ्यो स्वाहा सर्वत्रैवादृष्टं सर्वत्रैवानायुष्टं देवतमुष्मै स्वाहा अग्नेः षष्ठगते स्वाहा वास्तुपते नमः वास्तुपते स्वाहा यन्मात्मनम् इन्दाबोधग्निस्तत्पुनराः जातवेदावचिष्णे स्वाहा पुनरग्निश्चक्षुरात् पुनिन्द्र बृहस्पति पुनर्म्याश्वाजं चक्षात्मक्षो स्वाहा इष्टेभ्य स्वाहा वसनिष्ठेभ्य स्वाहा भेषणदृष्टै स्वाहा निष्कृत्यै स्वाहा द्योराध्यै स्वाहा देवीभ्य स्वाहा तनूभ्य स्वाहा रुद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा आस्त्रावितमत्यास्त्रावितं षट्कुलमत्योः किञ्चिग्नि अतिरिक्तं कर्मणो क्षेनमग्नः परमान् प्रणीतिकल्पयन् स्वाहा देवान् स्वाहा यथोऽस्य धीमहि स्वाहा समितेजोस्तेजोमेधे स्वाहा यमस्य धीमे त्योर्मे पाहि स्वाहा सूर्यधीमे चक्षुर्मे पाहि स्वाहा सोमस्य धीमे चित्तमे पाहि स्वाहा वायुर्धीमे प्राणान्मे पाहि स्वाहा ब्रह्मणो धीमे बुद्धिमे पाहि स्वाहा सप्तते अग्ने समित सप्तः सप्त सद्धाम प्रियाणि सप्तहोत्राः शुद्धात्वान्ति सप्तयो निरावण स्वागतेन स्वाहा अग्निर्भुक्तं वेदिर्भुक्तं देवभुक्तं पतिभुक्तं ओषधिवनस्पतिं दर्वाश्च भुक्तं अग्निर्जीर्णं वेद जीर्णं देव जीर्णं पतिः जीर्णं ओषधिवनस्पतिं दर्वाश्च जीर्णं स्वाहा समन्तां भयशाक्तेन समादित्यै वसुभिः समृद्धैः समिन्द्रेण श्वेभिर्देवेभिरन्तां दिव्यं नभो गच्छति यत्स्वाहा सप्तते अग्ने समितः सप्तः सप्तः सप्ताम प्रियाणि सप्तहोत्राः सप्तात्वान्ति सप्तयो निरावण स्वागतेन स्वाहा अग्निस्त्रिपदौ वेदस्त्रिपदौ देवस्त्रिपदौ ऋषिस्त्रिपदौ ब्रह्माद्यास्त्रिप्यन्तां वोषधर्णस्पतिं दर्वास्य दिप्यन्तां
यदक्षप्रदामः प्रदामः साक्ष्यमस्तु त्रिप्यन्ताम् ऐतेन मुखस्थाः हनुमतेन मुखस्थाः सरस्तेन मुखस्थाः देशवितः प्रासाभिः पवित्रमसि पवित्रं मे भूयात् स्वाहा पूर्णमसि पूर्णं मे भूयात् स्वाहा चेष्टा राजाः देवात्रियमाद्यन्तां दक्षिणतः आप्यायन्त्वा मा भवोषधयो मरुदां पृषदेश्च दिवं गच्छदतो नोष्टिमेरे स्वाहा शुद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यं सर्वयज्ञकृतं भवेत् अग्निमारुतयोद्धूतिः आदित्यस्वमो नमः त्रियायुषं यमदग्ने कस्तवस्य त्रियायुषं तद्देवानां त्रियायुषं त्रियायुषं दीर्घायुष्याय बलाय कृताय जपते त्रियायुषं आपोहिष्टामयोस्थान ऊर्जेदादना महेरणाय चक्षे मात्रः तस्मारङ्गमापोश्चक्ष्याय स्मृता आपो जनेतादिनः यत्यग्ने तेजस्वीनाहं तेजस्वी भूयासमस्त्यग्ने वर्चस्वीनाहं वर्चस्वी भूयासमस्त्यग्ने हरस्तीनाहं हरस्ती भूयासं मयि मेधां मयि प्रजां मयग्निस्तेजो दातु मयि मेधां मयि प्रजां मयीन्द्रियन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्योद्भ्राजो दातु चोक्षुरुन्दृशे कायेन वाचा मनसेन्द्रियैर्वा वृद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि ब्रह्मणे नमः सोमाय नमः यथास्थानं यथासुखं प्रवेशयामि अग्निपुरुषाय नमः शिरोधारं निवेदयामि अग्निम् आदित्यं प्रगच्छ सर्वं श्रीभूनीलास्मे श्रीनिवासार्पणमस्तु।
తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. వినా వెంకటేశం ననాథో ననాథః, సదా వెంకటేశం స్మరామి స్మరామి. హరే వెంకటేశ ప్రసీద ప్రసీద, ప్రియం వెంకటేశ ప్రయచ్ఛ ప్రయచ్ఛ.